श्री गणेशाय नमः, श्री सरस्वत्यै नमः, श्री वेदपुरुषाय नमः, श्री गुरुचरणकमलेभ्यो नमः। हरिः ओम मनो ज्योतिर्जुगदामादस्य बृहस्पतिर्जज्ञमिमन्तनो त्वरिष्ठं जज्ञगुं समिमन्ददातु विश्वे देवास इहमादयन्तामों प्रतिष्ठ। ओम हृदयाय नमः। हरिः ओम अवोदग्निः समिदा जनानं प्रतिधेनुमिवायति मुखासम्म यव इव प्रभया मुज्जिहानाः प्रवानवः श्रीसतेना समक्ष। ओम श्रीशे स्वाहा। हरिः ओम मूर्धानन्दिवो अरतिं पृथिव्या वैश्वानरमृत आजातमग्निं कविगुं सम्राजमतिथिं जनानाम सन्नापात्रं जनयन्त देवाः। ओम शिखाय वसत। हरिः ओम मर्माणि ते बर्मणा चातयामिषो मस्त्वाराजामृतेनानुगस्ताम् गुरुर्वरीयो वरुणस्ते कृणोतु दयन्तन्त्वानुदेवा मदन्तु। ओम कवचाय ओम। हरिः ओम विश्वातस्तक्षुरुत विश्वातो मुखो विश्वातो बाहुरुत विश्वातस्पात् सम्बाहुभ्यान्दमति सम्पतत्रैर्द्यावा भूमि जनयन् देव एकः। ओम नेत्रत्रयाय वसत। हरिः ओम मानस्तोके तनये मान आयुतिमानो गोकुमानो अश्वे गुरीरिकः मानो वीरानुद्रभामिनो बरीरेह विमन्तः सतमित्वा हवामहे। ओम अस्त्राय पच। ध्यायन्नित्यं महेशं रजतगिरिनिभं चारुचन्द्रावतं सं रत्नाकल्पोज्ज्वलाङ्गं परशुमृगवर इतिहस्तं प्रसन्नं पद्मासीनं समन्तात्सु तममर्गणैर्व्याघ्रपीतिं वसानं विश्वाद्यं विश्ववन्द्यं निखिलभयहरं पञ्चवक्त्रं त्रिनेत्रम्। ओम नमः पार्वतीपतये। हर हर महादेव। हरिः ओम गणानान्वा गणपतिगुं हवामहे प्रियाणान्वा प्रियपतिगुं हवामहे निरीनान्वा निरीपतिगुं हवामहे वसो मम आहमजानि गर्भगमा त्वमदासि गर्भधम् गायत्री त्रिष्टुप्जगत्यनुष्टुप् सह बृहद्युष्णीहाककुक्षु जीविः सम्यन्तु त्वा द्विपदाजास्तुपदास्त्रिपदाजास्तकपदाः वितन्दाजास्तसतन्दाः शुचीभिः सम्यन्तु त्वा सह स्तोमाः सह छन्दस आवृतः सह प्रमारिकयः सप्तदैव्याः पूर्वेकं पन्थामनुदृश्यरीरा अन्वारे धीरे रत्यो नरस्मिन् जग्जागतो दूरमुदैति दैवं तदुसुप्तस्य तथैवैति दूरङ्गमं ज्योतिकं ज्योतिरेकं तन्मे मनः शिवसङ्कल्पमस्तु। जेन कर्मण्यपशुमणिकीणो जल्ने क्रीडवन्ति विदते कुदीराः यदपूर्वं जक्षवन्तः प्रजानन्तन्मे मनः शिवसङ्कल्पमस्तु। यत्प्रज्ञानमुत चेतो धृतिश्च ज्योतिरन्तरमृतं प्रजासु यस्मन्नरिते किञ्चन कर्म क्रियते अन्मे मनः शिवसङ्कल्पमस्तु। जेनेदं भूतं भुवनं अविख्यत् परिगृहीतममृतेन सर्वं येन जिन्यस्तायते सप्तभूता तन्मे मनः शिवसङ्कल्पमस्तु। यस्मिन् रजः सामजदुगुंहि यस्मिन् प्रतिष्ठिता रतना भाविवाराः यस्मिंश्चित्तगुं सर्वमूतं प्रजानं तन्मे मनः शिवसङ्कल्पमस्तु। सुखारथिरस्वानि वचन्मनुष्यान्ये नीयते विशुभिवार्चिन इव प्रतिष्ठन् जडजिरन्तविष्ठन् तन्मे मनः शिवसङ्कल्पमस्तु। हरिः ओम सहस्रशीरेखा पुरुषः सहस्राक्षः सहस्रपात् सभूमिगुं सर्वतस्वत्वा यतिष्ठदशाङ्गुलं पुरुष एवेदगुं सर्वं जगूतं जस्वाव्यं उतामृतत्वशेषानो जरन्नेनादिरोहति एतावानस्य महिमा तो जायांस्तपुरुषः पादोश विश्वाभूतानि त्रिपा तस्यामृतं दिवि त्रिपादूर्ध्व उदेत् पुरुषः पादोषेहा भवत् पुनः ततो विश्वं जग्रामत्सासन नसने अभि ततो विराड जायत विराजो अधिपुरुषः
सजातो अत्यरिच्य तपस्तात् भूमिमथो पुरः तस्मात् यज्ञात् सर्वभूतः संवृतं प्रेकदार्जं पशुंस्तांस्तक्रे वायव्या नारण्याग्रम्यस्तदे तस्मात् यज्ञात् सर्वभूतरेतः सामानि जज्ञिरे छन्दागुंसि जज्ञिरे तस्मात् यजुस्तस्मादजायत तस्मादस्वा अजायन्त जेकेतो भयादतः तावोह जज्ञिरे तस्मात् जाता अदावयः तं जज्ञं वरेहि प्रोक्षन् पुरुकन् जातमगतः तेन रेवा अयदन्त साध्या रेखयश्चे यत्पुरुखं व्यददुः कथिताभ्य कल्पयन्न मुखं किमस्यासि किं बाहु किमुरुपादा उच्यते ब्राह्मणोऽस्य मुखमासीद्बाहुराजन्यः प्रेतः पुरुत तस्य यद्वैश्यः पद्यागुशूद्रो अजायत चन्द्रमा मनसो जातस्तक्षोः सूर्यो अजायत श्रोत्राद्वायुश्च प्राणस्य मुखादग्निरजायत नाभ्या आसीदन्तरिक्षगुं शिष्णुर्द्यौः समवर्तत पद्यां भूमिर्दिशः श्रोत्रा तथा लोकान् अकल्पयन् यत्पुरुषेण हविका देवा जज्ञमतन्वत वसन्तोषासीदाजं गृह्महित्वः शरद्भिः सप्तास्यासन् परितयस्त्रीः सप्तसमिधः कृताः देवा जज्ञन् तन्वाना अवदन् पुरुषं पशुं यज्ञेन जज्ञमयजन्त देवास्तानि धर्माणि प्रथम न्यासन्न देहनाकं महिमानः ससन्त यत्र पूर्वे साध्याः सन्ति देवाः अद्यः संवृतः पृथिवीरसात विश्वकर्मणः समवर्तताग्रे तस्य त्वष्टाविदधरूपमेति तन्मर्त्यस्य देवत्वमादानमग्रे वेदाहमेतं पुरुषं महान्तमादित्यवर्णन्तमसः परस्तात् तमेव विदित्वादि मृत्युमेति नान्यः पन्था विद्यते यनाय कदा प्रतिस्तर्तिर्गर्वे अन्तर्जायमानो बहुधा विजायते तस्य दोनिं परिपश्यन्ति धीरास्तस्मिन् अतस्तुर्भुवनानि विश्वा जो देवेभ्य आतपतिजो देवानां पुरोहितः पूर्वो जो देवेभ्यो जातो नमो ऋताय ब्रह्मणे ऋतं ब्रह्मन् जनयन्तो देवा अवेदब्रुवन्न यस्त्वैवं ब्राह्मणो विद्या तस्य देवा असन्वसे श्रीसते लक्ष्मीश्च पत्न्या बहोरात्रे पार्श्वे नक्षत्राणि रूपमस्मिनौ जातं स्नन्निघाणामुम्महिकार सर्वरोगं महिकार हरिः ॐ आसुः श्रीसानो मृगवो नवीमो गणागणः क्षोगणस्तरे गणीनं संक्रन्दनो निमित्त एकवीरः शतगुंसेना अजयत्साकमिन्द्रः संक्रन्दनेनानिमितेन विष्णुना युत्कारेण दुष्टवनेन विष्णुना कवीन्द्रेण जयतत्सहध्वंजुतो नरपितुहस्तेन वृष्णा सपिकुहस्तैः सनिखङ्गिविल्वसी सगुंस्तस्ता सयुध इन्द्रो गणेन सगुं सृष्टजित्सोमपाबाहु सर्व्युग्रदन्वा प्रतिहिताभिरस्ता बृहस्पते परिदीयारते नरभ्यो हामित्रा अपवादत्मानः प्रवञ्जन् सेनाः प्रमीळो दुरादयन्नस्माकमेत्यभिता रथानम् बलविज्ञायस्तवीरः प्रवीरः सहस्वान्वादि सहमान उग्रः अविवीरो अविसत्वा सहो जातैतमिन्द्ररथमा तिष्ठगोवित्ता गोत्रविदङ्गो इदं वज्रबाहुञ्जयन्तमग्मप्रमेयन्तमोदसा इमगु सदाता अनुवीर यद्वमिन्द्रगु सखायो अनुसगु प्रवद्वम् अभिगोत्राणि सहसा गाहमानोदयो वीरः शतमन्युरिन्द्रः दुष्टवनः प्रेतनाकारद्युद्योस्माकगु सेना अवतु प्रयुत्सु इन्द्र आसन्नेता बृहस्पतिर्दक्षिणा जज्ञः पुर एतु सोमः देवसेनानामभिवञ्जति नन्दयन्ति नम् मरुतो जन्त्वगम् इन्द्रस्य विष्णो वरुणस्य राज्ञ आदित्यानां मरुतागु सर्द उग्रं महामनसं भुवनचवानङ्गोको देवानन्दयतामुदस्तात्
उत्तरेखाय मघवन्ना जुधानि चत्वारं मामकानं मनागुंसि उत्तित्रहन्वाजिनं वादिनन्युतधानं जयतं चन्तु गोभाः अस्माकमिन्द्रः संवृते कद्वजेखस्माकं जाहि खपस्तादयन्तु अस्माकं वीरा उत्तरे भवन्तस्मा उदेवा अवता अवेगु अमिखन्दितं प्रतिलोभयन्ति प्रेणाङ्गन्यत्वे परेहि अभिप्रेहि नितहरित्सुशोकैरन्देनामितास्तमसा सतन्ताम् अवदृष्टा परापततरपे ब्रह्मसगु सीते गच्छा मित्रं प्रपद्य स्वामामिहं चन्दनोऽसिकः प्रेता जयता नर इन्द्रो वः कर्म दत्ततु उग्रावः सन्तु बाहवो नादृख्याद्यथा तथा असो जसेना मरुतः परेखम् अप्येति न ओदसास्पदमाना तङ्गुहत तमसा भद्रतेन जसामि अन्यो अन्यन्न जानन्न जप्रवाणाः सम्पतन्ति कुमाराभिषिखा इव तन्न इन्द्रो बृहस्पतिरदितिः सर्म जक्षतु विश्वाः सर्म जक्षतु मर्माणि ते वर्मणाधारयामि सोमस्वाराधामृतेनानुपस्तम् उरुर्वरीयो वरुणसे क्रीडोतु जयन्तं त्वानुदेवा मदन्तु हरि ओम विप्रातिः पिबतु सौम्यं मध्वायुर्दधत्यज्ञपता बहिरुतं वातजूतो जो अभिरक्षति मना प्रदाः उपोह पुरुधा विराजति उदुचन्द्रातवेदसन्देवं वहन्ति केतवः त्रिशे विश्वाय सूर्यं जेनापावकचक्षसावुरन्यन्तं जनानु त्वं वरुण पश्यसि दैव्यापत्वर्जु आगतगु रथेन सूर्यत्वचा मध्वा जज्ञगु समञ्जाते तं प्रह्नतायं वेनश्चित्रं देवानम् तं प्रह्नता पूर्वधा विश्वधे मधा ज्येष्ठतादिं वरेहि कादगु स्वर्विदं प्रतिशीलं तेजनन्दो हसेतु निमासुन् तयन्तमनुयासु वर्धसे अयं वेनस्तोदयकृष्णिगर्भा ज्योतिर्धरायुरजसो इमाने इममपागुसङ्गमे सूर्यस्य शिशुन्न विप्रामतिवीर्यन्ति चित्रं देवानामुदगाधनिकं चक्षुर्मित्रस्य वरुणस्याग्नेः आप्राद्या वा पृथिवी अन्तरिक्षगु सूर्य आत्मा जगतस्तस्तुतस्थ आन इरादिर्विदधे सुस्वस्ति विश्वानरः सविता देवहेतु अपि जथा जुगानो मत्सथानो विश्वन्दगदपि विश्वे मनीखा यदद्य कत्र पित्रहन्नुदगा अविसूर्यः सर्वन्तरिन्द्रते वसे अरणिर्विश्वदरे ततो ज्योतिष्क्रीडसि सूर्यः विश्वमावासिरोदनम् सूर्यस्य देवत्वन्तन्महित्वं मध्याकर्तोर्विततगु संजवार जरेदयुक्तः हरितः सतस्थादादादिवातस्तनुते श्रीमस्मै तन्मित्रस्य वरुणस्याभिचक्षे सूर्यो रूपं प्रेणुतेद्यो रूपस्ते अनन्तमन्युद्धुसतस्य पादः कृष्णमन्यधरितः संभरन्ति वन्महासि सूर्यबला विद्यमहासि महस्ते सतो महिमा पनस्यते तारेव महासि सूर्यस्रवसा महासि तत्रादेव महासि मन्ना देवानाम सूर्यः पुरोहितो विभुज्योतिरदाभ्यं श्रायन्त इव सूर्यं विश्वेदिन्द्रस्य भक्षत वसूनिजाते धनमान ओजसा प्रतिभागन्नदीरिम अध्यादेवा उदिता सूर्यस्य निरगु अतः विप्रेता निरवध्यात तन्नो मित्रो वरुणो मामहन्तामदितिः सिन्धुः पृथिवी उतद्योः आकृष्णेन रजसा वर्तमानो निवेशयन्नमृतं मर्त्यन्त हिरण्ययेन सविता रथेन देवो जातिभुवनानि पश्यन् हरि ओम नमस्ते रुद्रमन्यव उतोत इकवे नमः
बाहुभ्यामुदते नमः जाते रुद्रशिवा तनूरघोरा पापकाशिनी तया न सन्वासन्तमया गिरिसन्ता हिताकशीः यामि तुङ्गिरिसन्तहस्ते विवर्घ्यस्तवे शिवाङ्गिरिततां कुरु माहि कुंसीः उरुकं जगत्ता शिवेन वतसा त्वा गिरिसाथा वदामसि यथा नः सर्वमि जगदयत्मधु सुमना असत्ता अद्यभूतदधिपत्ता प्रथमो दैव्यो विकक्क अहिंस सर्वान्दं वयं सर्वात् जातु अन्योदरातिः पराशुभ असोजसाम्रो अरुण उत बभ्रुः सुमङ्गलः जेतयेन गुरुद्रा अभितो दिक्षुश्रिताः सहस्रशो वैखा गुहे दीमहे असौजो बसर्पति नीलग्रीवो विलोहितः उतैरङ्गोपा अदृशन्नदृशन्नुदहार्यः सदृष्टो मृगयातिनः नमोऽस्तु नीलग्रीवाय सहस्राक्षाय मीडुके अथो जे अस्य सत्त्वानो अन्तेभ्यो करन्नमः प्रमुञ्चतन्वनस्त्वमुभयोराग्निर्जन्म यास्तते हस्त इकवः पराता भगवो बप विजन्धनुः कपर्दिनो विशल्यो बाणवाहुत अनेशन्यस्य जातिकव आहुरस्य निखङ्गति जातेर्निदुष्टमहस्ते बभूवते धनुः तयास्मन् विश्वतस्त्वमयस्मया परिभूत परिते धन्वनो हेतिरस्मन् वृणक्तु विश्वतः अथो ज इकुदिस्तवारे अस्मन्निदेहितम् अवकत्य धनुष्टगुं सहस्राक्षसते कुरे निसिर्ज सल्यानामुखा शिवो नः सुमना भव नमस्त आयुधायानाथताय विष्णवे उभाभ्यामुदते नमो बाहुभ्यां तव धन्वने मानो महान्तमुत मानो अर्वकं मान उक्षन्तमुत मान उक्षितं मानो बदीः पितरं मोदमातरं मानः श्रियास्तन्नो रुद्ररीरिकः मानस्तोके तनये मान आयुधि मानो गोकुमानो अश्वे कुरीरिकः मानो वीरानुद्रभामिनो बधीरेह विमन्तः सदमित्वा हवामहे नमो हिरण्यबाहवे सेनान्येति शान्तपतये नमो नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनां पतये नमो नमः सपिञ्जराय त्वीकीमते पतीनां पतये नमो नमो हरिकेशायोपवीतिने पुष्टानां पतये नमो नमो बभ्रुषाय नमो बभ्रुषाय व्याधिनेनानां पतये नमो नमो भवस्य हेते जगतां पतये नमो नमो रुद्राय तथायिने क्षेत्राणां पतये नमो नमः सुताय हन्ते बाणानां पतये नमो नमो रोहिताय सपतये वृक्षाणां पतये नमो नमो भुवन्तये वारिवस्तितायो गदीनां पतये नमो नमो मन्त्रिणे पारिदाय कक्षाणां पतये नमो नमः उचैर्घोषाय कन्दये ते पतीनां पतये नमो नमः कृष्णाय तया नमः कृष्णाय तया धावते सत्त्वानां पतये नमो नमः सहमानाय निव्याधिन आद्यादिनीनां पतये नमो नमो निगङ्गिने ककुभाजस्ते नानानां पतये नमो नमो निजेरवे परितराय रण्यानां पतये नमो नमो वंशते परिवंशते स्थायुनां पतये नमो नमो निगङ्गिन इकुधिमते तस्कराणां पतये नमो नमः श्रीकाभ्यो जिगाभु सद्यो मुस्नतां पतये नमो नमो श्रीमद्भ्यो नपन्तरभ्यो विकन्तानां पतये नमः नमः उष्णीकिणे गिरितराय पुरन्तानां पतये नमो नमः इकुमद्भ्यो तन्वादिभ्यस्तभो नमो नमः आतन्वानेभ्यः प्रतिददानेभ्यस्तभो नमो नमः आयच्छभ्यो शभ्यस्तभो नमो नमो विषेदभ्यः नमो विषेदभ्यो विद्याभ्यस्तभो नमो नमः स्वपभ्यो दाग्रभ्यस्तभो नमो नमः शयानेभ्यः आसीनेभ्यस्तभो नमो नमः तिष्ठभ्यो ताभ्यस्तभो नमो नमः सभाभ्यः
सभापतिभ्यस्तवो नमो नमो सेभ्यो स्वपतिभ्यस्तवो नमो नमः आव्यारिणीभ्यो विविद्यन्तिभ्यस्तवो नमो नमः उगणाभ्यस्त्रिगुहतिभ्यस्तवो नमो नमो गणेभ्यः नमो गणेभ्यो गणपतिभ्यस्तवो नमो नमो व्रातेभ्यो व्रातपतिभ्यस्तवो नमो नमो वृक्षेभ्यो वृक्षपतिभ्यस्तवो नमो नमो विरूपेभ्यो विश्वरूपेभ्यस्तवो नमो नमः सेनाभ्यः नमः सेनाभ्यः सेनानिभ्यस्तवो नमो नमो रथिभ्यो अरथेभ्यस्तवो नमो नमः क्षत्रिभ्यः संग्रहीतेभ्यस्तवो नमो नमो महभ्यो अर्वकेभ्यस्तवो नमः नमस्ताक्षभ्यो रथकारेभ्यस्तवो नमः कुलालेभ्यः कर्मारेभ्यस्तवो नमो नमो निकालेभ्यः कुञ्जिष्ठेभ्यस्तवो नमो नमः स्वनिभ्यो मृगयुभ्यस्तवो नमो नमः स्वाभ्यः नमः स्वाभ्यः स्वपतिभ्यस्तवो नमो नमो भवाय च रुदाय च नमः सर्वाय च पशुपतये च नमो नीलग्रीवाय च शितिकण्ठाय च नमः कपर्दिने नमः कपर्दिने च युक्तकेशाय च नमः सहस्राक्षाय ततधन्वने च नमो गिरिशयाय च शितिविष्टाय च नमो निदुष्टमाय चे कुमते च नमो रस्वाय च वामनाय च नमो बृहते च परिकीयते च नमो विद्याय च सभृजे च नमो व्याय च प्रथमाय च नमः आसवे साजिराय च नमः शीघ्राय च शिष्याय च नमः पूर्ण्याय च प्रसन्नाय च नमो नादेयाय च विद्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वदाय च परदाय च नमो मध्यमाय च पगल्भाय च नमो दगन्याय च बुधन्याय च नमः शोभ्याय च प्रतिसर्जाय च नमो क्षम्याय च नमः श्लोभ्याय च वसन्याय च नमः उर्वर्याय च कल्याय च नमो बन्याय च चाय च नमः सवाय च प्रतिसवाय च नमः आशुतेराय च सुरताय च नमः सुराय च भवेदिने च नमो बिल्विने च कवचिने च नमो वर्मिणे च वरूदिने च नमः श्रुताय च श्रुतसेनाय च नमो दुन्दुभ्याय च हनन्याय च नमो कृष्णवे तपमिषाय च नमो निभङ्गिने च कुतिमते च नमस्तीक्ष्णे खवेतायुधिने च नमः आयुधाय च सुधन्वने च नमः श्रुत्याय च पथ्याय च नमः हत्याय च नित्याय च नमः कुल्याय च सरस्याय च नमो देयाय वैसन्ताय च नमः कुप्याय च भट्याय च नमो विद्याय च तप्याय च नमो मेघ्याय च विद्युत्याय च नमो वरेक्याय च नमो वात्याय च रेज्ञाय च नमो वास्तव्याय च वास्तुपाय च नमः सोमाय च रुद्राय च नमः साम्राय तारुणाय च नमः संगवे च पशुपतये च नमः उग्राय च भीमाय च नमो उग्रेवराय च दुरेवराय च नमो मन्त्रे च हनियसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्काराय नमः संभवाय च मयोभवाय च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमः पर्याय च नमः स्वतरणाय चोतरणाय च नमः स्थिर्याय च कुल्याय च नमः सत्याय च पिन्याय च नमः शिकत्याय च प्रवद्याय च नमः ईगुशिलाय च क्षायणाय च नमः कपदिने च पुलस्तये च नमः हिरण्याय च प्रप्रत्याय च नमो वज्राय व्रज्याय च गुष्ठ्याय च नमः कल्याय च यज्ञाय च नमो ऋतज्याय च निरेक्ष्याय च नमः कट्याय च गौरेष्ठाय च नमः सुक्त्याय च हरियाय च नमः पागुंसव्याय च रदस्याय च नमो लोभ्याय च लभ्याय च नमः उर्वर्याय च सुर्व्याय च नमः पर्णाय च पर्णतदाय च नमः दूर माणाय च हीनते च नमः आहितते च प्रभिदते च नमः इतुभ्यो धनुष्कृत्यस्तभो नमो वः गिरिकेभ्यो देवानागुहृदयेभ्यो नमो विचिन्वत्येभ्यो नमो विच्छिन्नेभ्यो नमः आनिर्हतेभ्यः
रापे अन्धसस्पते दरिद्रनीललोहित आसम्प्रदानामेकं पशूनाम् एर्मारुङ्मोचनः किञ्चना ममत्त इमारुद्राय तपसे कपर्दिनेक्षायतीरास्यभरामहेमती यथा तमसद्विपदे चतुष्पदे विश्वं पुष्टाङ्ग्रामे अस्मिन्ननातुरम् याते रुद्रशिवा तनुः शिवा विश्वाहा वेकधि शिवारुतस्य वेकजितयानो मृडजीवसे परिणो रुद्रस्य हेतिर्वृणक्तु परित्वे कस्य दुर्मतिरगायुः अवस्थिरामघपत्यस्तनुमित्वस्तु गायतनया मृड निदुष्टमशिवतमशिवो नः सुमना भव परमे वृक्ष आयुधन्निधाय प्रीतिं वसान आदरपिनाकं चित्रदागहि दिगिरिद्रविलोहित नमस्ते अस्तु भगवः यास्ते सहस्रगुं एतयोन्यमस्मनिव बन्धुताः सहस्राणि सहस्रशो बाहवस्तव एतयः तासामिशानो भगवः पराधीना मुखाकरे असंख्याता सहस्राणि ते रुद्रा अतिपुण्यम् एकागुसहस्रयोधने वदन्वानि तन्मसि अस्मिन् महत्यर्णवेन्तरिक्षे भवादि एकागुसहस्रयोजने वदन्वानि तन्मसि नीलग्रीवाः शितिकण्ठादिबगु रुद्रा उपस्थिताः एकागुसहस्रयोधने वदन्वानि तन्मसि नीलग्रीवाः शितिकण्ठाः सर्वा अधः क्षमासराः एकागुसहस्रयोजने वदन्वानि तन्मसि ये वृक्षे कुशपिण्डरा नीलग्रीवा तिरोहितः एकागुसहस्रयोजने वदन्वानि तन्मसि ते भूतानामधिपतयो विशिखासः कपदिनः एकागुसहस्रयोजने वदन्वानि तन्मसि ते पथं प्रतिरक्षय एलभेदा आयुर्जुरः एकागुसहस्रयोजने वदन्वानि तन्मसि ते तीर्थानि प्रतरन्ति श्रीका हस्तानि खङ्गिनः एकागुसहस्रयोजने वदन्वानि तन्मसि चिन्ने कुपित्यन्ति पात्रे कुपिवतु धनन्न एकागुसहस्रयोजने वदन्वानि तन्मसि च एतावान् तत्तभूयानुतस्तदिषु रुद्रावितस्थिरे एकागुसहस्रयोजने वदन्वानि तन्मसि नमोऽस्तु रुद्रेभ्यो जे दिवि जे कम्बरे कमिकवा तेभ्यो दश प्राचीर्दश दक्षिण दश प्रतीचिर्दशोदीचिर्दशोर्ध्वाः तेभ्यो नमो अस्तु तेनो बन्तु तेनो मृडयन्तु ते जन्विग्मो दशानो द्वैस्थितमे कञ्जम्भे धर्मः नमोऽस्तु रुद्रेभ्यो जे अन्तरिक्षे जे खम्बात इकवः तेभ्यो दश प्राचीर्दश दक्षिण दश प्रतीचिर्दशोदीचिर्दशोर्ध्वाः तेभ्यो नमो अस्तु तेनो बन्तु तेनो मृडयन्तु ते जन्विग्मो व्यस्तनो द्वैस्थितमे खन्दम्बे दद्मः नमोऽस्तु रुद्रेभ्यो जे पृथिव्यां जे खामन्ननिखवः तेभ्यो दश प्राचीर्दश दक्षिण दश प्रतीचिर्दशोदीचिर्दशोर्ध्वाः तेभ्यो नमो अस्तु तेनो बन्तु तेनो मृडयन्तु ते जन्विग्मो व्यस्तनो द्वैस्थितमे खञ्जम्भे दद्मः हरि ओम नमस्ते रुद्रमन्यव उतोत इकवे नमः बाहुव्यामुदते नमः जाते रुद्रशिवा तनूरघोरा पापकाशिनी तया न सन्वासन्तमया गिरिसन्ता ईशाकसीः यामि कुङ्गिरिसन्तहस्ते विवर्घ्यस्तवे शिवाङ्गिरित्रतां कुरु माहि गुंसीः कुरुकं जगत् शिवेन वदसात्वा गिरिसार्था वदामसि यथा नः सर्वमि जगदयत्मगुं सुमना असत्ता
अत्यभूतदधिभक्ता प्रथमो दैव्यो विकक्क अहिंस्त सर्वान्दं भयं सर्वात् जातु अन्यो दरातिः पराशुभ असौ जस्ताम्रो अरुण उत बभ्रुः सुमङ्गलः जेतैन गुरुद्रा अभितो दिक्षुश्रिताः सहस्रशो वैखा गुहेन धीमहे असौ जो सर्पति नीलग्रीवो विलोहितः उतैनङ्गोपा अदृशन्नदृशन्मुदार्यः सदृष्टो मृडयादिनः नमोऽस्तु नीलग्रीवाय सहस्राक्षाय मीदुके अथो जे अस्य सत्त्वानो अन्तेभ्यो करन्नमः प्रमुञ्चदन्वनस्त्वमुभयोरात्म्योर्जन्म यास्ते हस्त इकवः स्वराता भगवो बभ विजन्धनुः कपर्दिनो विशल्यो बाणवाहुत अनेशन्यस्य जातिकव आभुरस्य निखङ्गति जादेहे तिर्मिदुष्टमहस्ते बभूवते धनुः तयास्मन् विश्वतस्त्वमयस्मया परिभूत परिते धन्वनो हेतिरस्मन् वृणक्तु विश्वतः अथो ज इकुदिस्तवारे अस्मन्निवेहितम् अवतत्य धनुष्टभु सहस्राक्षसते कुदे निसिर्ज शल्यानामुखाशिवो नः सुमना भव नमस्त आयुधाय नातताय विष्णवे उभाभ्यामुदते नमो बाहुभ्यां तव धन्वने मानो महान्तमुत मानो अर्भकं मान उक्षन्तमुत मान उक्षितं मानो बदीः पितरं मोदमातरं मानः प्रियासन्नो रुद्ररीरिकः मानसोकेतनये मान आयुतिमानो गोकुमानो अश्वे कुरीरिकः मानो वीरानुद्रभामिनो वधीरेह विमन्तः सदमित्वा हवामहे हरिः ओम एकते रुद्रभागः सहस्रसाम्बिकया तन्दुःखस्वस्वाहैकते रुद्रभाग आकुस्ते पशुः अवरुद्रमधिमयि अवदेवं त्र्यम्बकं जठानो वश्य तत्करद्यतानः श्रेय तत्करद्यतान व्यवसाय यात्त नमस्ते रुद्रमन्यवहुतो तैभवे नमः बाहुभ्यामुतते नमः जाते रुद्रशिवातनुरघोरा पावकाशिनी अया न सन्वासन्तमया गिरिसन्ताविताकसीः न संविदाथ इमा तदा नन्यतुमाकमन् परं बभूव निहारेण प्रवृता तल्प्यासा सुकृता उपसा सस्तरन्ति विश्वकर्मा अज्जनिष्ठदेव आदिगन्धर्वो अवद्वितीयः तृतीयः पिता धनितौ कदीनामपाङ्गतं व्यदधात् कुरुता निरुतमशिवतमशिवो नः सुमना भव परमे वृक्ष आयुधन्निधाय पीतम्बसान आचार विनाकं विप्रदागहि विकिरिद्रविलोहित नमस्ते अस्तु भगवः जाते सहस्रगुहे तयोन्यमस्मनिव पन्तुताः सहस्राणि सहस्रशो बाहवः सवहेतया सामिशानो भगवः पराचीनामुखाकृति असङ्ख्याता सहस्राणि देरुता अधिगुम्यम् एकागुसहस्रयोजने वदन्वानि तन्मसि वयगु सोमव्रते तव मनसनुकुविव्रतः प्रजावन्तः सचेमहि एकते रुद्रभागः सहस्रस्राम्बिकया तन्दुःखस्वस्वाहैकते रुद्रभाग आकुस्ते पशुः अवरुद्रमधिमय्यवदेवं त्र्यम्बकं यथानो वशस्करद्यतानः श्रेयसस्करद्यतानो व्यवसाय यत्त वेकजं शिवेकजं गवे स्वाय पुरुषाय वेकजं सुखं मेघाय मेख्यै त्र्यम्बकं जटामहे सुगन्धिं पुष्टिवर्धनम् पूर्वारुकविभवन्दनान् मृत्योर्मुक्षीयमामृतात्ता त्र्यम्बकं जटामहे सुगन्धिं प्रतिवेदनं पूर्वारुकमिव वन्दनादितो मुक्षीयमामुतः एतते रुद्रवसन्तेन परो मुदवतोति अवततन्वापिनाकावसः स्वितिभासा अयिगुं सन्नः शिवोतिः राजयुगं जमदग्नेः कस्य कस्य त्रायुगं यद्देवे कुत्रायुगं तन्नो अस्तुतायुगं शिवो नामाशिश्वरीस्ते पिता नमस्ते अस्तु मामा इगुंसीः निवसयम्यायुधेन प्रधाननाय राय स्पोघाय सुप्रदा स्वाय सुवीर्याय हरिः ओम उग्रस्तभीमस्तदान्तस्तरुनिश्च सासवांसाभियुक्तात् विक्षेपः स्वाहा
अग्निगुहृदयेन शनिगुहृदयाग्रेण पशुपतिं कृष्णहृदयेन भवं जग्ना सर्वं मतस्नाभ्यामीशानं मन्युना महादेवमन्तः परे सभ्येनो गन्धेवं वनिष्ठुना वसिष्ठनुः सिंहिनिकोश्याभ्याम् उग्रल्लोहितेन मित्रगुं सौव्रतेन रुद्रं दौर्व्रतेनिन्द्रं प्रकीरेण मरुतो बलेन साध्यन् प्रमुदा पवस्य कण्ठ्यगुं रुदशान्तः पार्श्वं महादेवस्य चक्रितर्वस्य वनिष्ठः पशुपते पुरी तत्ता वाजस्तमे कसवस्तमे पयतिस्तमे कसितिस्तमे दीतिस्तमे कतुस्तमे षोडस्तमे श्लोकस्तमे श्रवस्तमे श्रुतिस्तमे ज्योतिस्तमे स्वस्तमे जज्ञेन कल्पन्तम् काणस्तमे पानस्तमे व्यानस्तमे सुस्तमे चित्तन्तम अधीतन्तमे वाक्तमे मनस्तमे चक्षुस्तमे श्रोतन्तमे रक्तस्तमे बलन्तमे जज्ञेन कल्पन्तम् इमां मे अग्न इष्टकारे नवः सन्त्वेकाचरसचरसतन्त सतन्त सहसन्त सहसन्त युतन्त युतन्त नियुतन्त नियुतन्त प्रयुतन् सार्भूतन्तन्यभूतन्त समुद्रसमध्यन्तान्तश्च परागसैतामे अग्न इष्टकारे नवः सन्त्वमुत मुग्निल्लोके विश्वतश्चक्षुरुत विश्वतो मुखो विश्वतो बाहुरुत विश्वतस्तात्त सम्बाहुक्यान्दमति सम्पतत्रैर्याव भूमि जनयन् देव एकः हरि ओम संवादं प्रपदे मनोजजुः प्रपदे सामप्राणं प्रपदे चक्षुः श्रोत्रं प्रपदे भागोदः सहौदो मयि प्राणापानो जन्मे चित्रं चक्षुकोरिदयस्य मनसो भाति तीणं बृहस्पतिर्मे तद्ददातु सन्नो भवतु भुवनस्य जस्पतिः ओं भूर्भुवः स्वः त्वया नचित आहुवधूति सदा प्रेदः सखा त्वया तशिष्टया प्रेता कस्वा सत्यो मदानं मगुहिष्ठो मत्सदन्ततः त्रिधा चिदारुदे पशु अभिगुणः सखीनामभिता चरित्रेणं सतं पास्युदीभिः कया त्वन्न उद्याभिप्रमन्दसे वेकन्न कया स्तोत्रिभ्य आवर इन्द्रो विश्वस्य राजति सन्नो अस्तु द्विपदे सन्तदुपदे सन्नो मित्रः संवरुणः सन्नो भवत्पर्यमा सन्न इन्द्रो बृहस्पतिः सन्नो विष्णुरुरुकमः सन्नो वातः स्ववतारु सन्न तपतु सूर्यः सन्नः गणितदेवः पर्जन्यो अविबर्हतु अहानि सम्भवन्तु नः सगुरात्रिः प्रतिदीयतम् सन्न इन्द्राग्नि भवतामवोभिः सन्न इन्द्रावरुणारातः सन्न इन्द्रापुकणा वाजतातौ समिन्द्र सोमासुविताय संयुक्तयोः सन्नो देवी रविषयतापो भवन्तु पीतये सञ्जोरविस्रवन्तु नः श्योना पृथिविनो भवानक्षरा निवेशनि यच्छानः सर्म सप्रथाः आपो ईशामयो भुवस्तान कुले लरातन महेरणाय चक्षसे जोवः शिवतमोरसस्य बाधयते हनः कुसतीरिव मातरः तस्मा अरंगमा भोजस्य चयाय दिन्वथ आभोधन यथा तनः योः शान्तिरन्तरिक्षगुं शान्तिः पृथिवी शान्तिरापः शान्तिरोहदयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्तिर्ब्रह्म शान्तिः सर्वगुं शान्तिः शान्तिरेव शान्तिः सामा शान्तिरेधि त्रिते त्रिगु हमामित्रस्य मा चक्षुषा सर्वाणि भूतानि समीक्षन्तम् मित्रस्याहं चक्षुषा सर्वाणि भूतानि समीक्षे मित्रस्य चक्षुषा समीक्षामहे त्रिते त्रिगु हमा जोक्ते सन्दृशिजिला संजोगे सन्दृशिजिला सम्मा नमस्ते हरसे सोचिके नमस्ते अस्वर्चिके अन्यास्ते अस्मत्पन्तु हेतयः पावको अस्मभ्यगुं शिवो भव नमस्ते अस्तु विद्युते नमस्ते स्तन इत्नवे नमस्ते भगवन्नस्तु जतः स्वः समीहसे जतो यतः समीहसे ततो नो अभयं कुरु सन्नः कुरु प्रजाभ्यो भयन्नः पशुभ्यः सुमित्रियान् आपको हरयः सन्तु दुर्मित्रियास्तस्मै सन्तु जोस्माते सीदन्तभयं द्विमः तत्चक्षुर्देव हितं पुरस्तात् शुक्रमुच्चरत् हसेम शरदः सतं दिवेम शरदः सतगुं सेनुयाम शरदः सतं शब्दवाम शरदः सतमरीणाः श्याम शरदः सतं भूयस्थ शरदः तथाच स्वस्ति प्रार्थनामन्त्राध्यायः हरिः ओम स्वस्ति न इन्द्रो वेदसभाः स्वस्ति नः पूषा विश्ववेदाः
स्वस्ति नस्तार्क्यो अरिष्ठनेमिः स्वस्ति नो बृहस्पतिर्ददातु ॐ पयः पृथिव्यां पय ओकदीकूपयो दिव्यन् परिक्षेपयोदाः स्वयस्वतिः प्रदिशः सन्तु मह्यम् ॐ विष्णोरराटमसि विष्णोः स्नप्रेस्थो विष्णोः शूरसि विष्णोर्ध्रुवोऽसि वैष्णवमसि विष्णवे त्वा ॐ अग्निर्देवता वातो देवता सूर्यो देवता चन्द्रमा देवता वसवो देवता रुद्रा देवता दित्या देवता मरुतो देवता विश्वे देवा देवता बृहस्पतिर्देवतेन्द्रो देवता वरुणो देवता ॐ सद्योजातं प्रपद्यामि सद्योजाताय वै नमो नमः भवे भवेनाति भवे भवस्वमं भवोद्भवाय नमः वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः बलविकरणाय नमो बलविकरणाय नमो बलाय नमो बलप्रमथनाय नमः सर्वभूतदमनाय नमो मनन्मनाय नमः अघोरेभ्यो अघोरेभ्यो घोरघोरतरेभ्यः सर्वेभ्यः सर्वसर्वेभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः ॐ तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्र प्रचोदयात् ईशानः सर्वविद्यानामीश्वरः सर्वभूतनामः ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्मा शिवो मेऽस्तु सदा शिवो मः ॐ शिवो नामासीश्वरी दिष्टे पिता नमस्ते अस्तु मामायिकोऽंसीः निवतयन्ययुगेन्नाध्याय प्रतनानाय रायस्पोकाय सुप्रदास्वाय सुवीर्याय ॐ विश्वानिदेव सवितर्दुरितानि पराशुभ शतत्रं तन्न आशुभ ॐ द्यौः शान्तिरन्तरिक्षगुं शान्तिः पृथिवी शान्तिरावः शान्तिरोषधयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्तिर्ब्रह्म शान्तिः सर्वं शान्तिः शान्तिरेव शान्तिः सामा शान्तिरेधि ॐ सर्वे खम्बा एकवेदाना गुरसो यसाम सर्वे कामे वैनमे तद्वेदाना गुरसेना विकिञ्चति ॐ शान्तिः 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 सुशान्तिर्भवतु सर्वारिष्ट शान्तिर्भवतु यदक्षर पदं भ्रष्टं मात्राहीनं च यद्भवेत् तत्सर्वं क्षम्यतां देव प्रसीद परमेश्वर ॐ श्री साम्ब सदाशिवार्पणमस्तु